ॐ अथ दुर्गा सूक्तम्। ॐ जातवेदसे सुनवामसो माम्। ॐ जातवेदसे सुनवाम सोमम् जातवेदसे सुनवाम सोमम् अराति यतो निदहाति वेदः। अराति यतो निदहाति वेदः अराति यतो निदहाति वेदः ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः। ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः पर्षदति स नः पर्षदधि स नः पर्षदधि दुर्गाणि विश्वा नावेव। दुर्गाणि विश्वा नावेव दुर्गाणि विश्वा नावेव सिन्धुन् दुरितात्यग्निः। सिन्धुन्दुरितात्यग्निः सिन्धुन्दुरितात्यग्निः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुन् दुरितात्यग्निः। स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुन्दुरितात्यग्निः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुन्दुरितात्यग्निः ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः। स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुन् दुरितात्यग्निः। ॐ जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुन्दुरितात्यग्निः जातवेदसे सुनवाम सोममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुन्दुरितात्यग्निः तामग्निवर्णां तपसा तामग्निवर्णान् तपसा तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीम्। ज्वलन्तीं वैरोचनीं ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम्। कर्मफलेषु जुष्टाम् कर्मफलेषु जुष्टाम् तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम्। तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीगं शरणम्। दुर्गान् देवीगं शरणम् दुर्गान् देवीगं शरणम् अहं प्रपद्ये सुतरसि तरसे नमः। अहं प्रपद्ये सुतरसि अहं प्रपद्ये सुतरसि तरसे नमः अहं प्रपद्ये सुतरसि तरसे नमः दुर्गां देवीगं शरणमहं प्रपद्ये सुतरसि तरसे नमः।
दुर्गां देवीगं शरणमहं प्रपद्ये सुतरसि तरसे नमः दुर्गां देवीगं शरणमहं प्रपद्ये सुतरसि तरसे नमः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः तामग्निवर्णां तपसां ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगं शरणमहं प्रपद्ये सुतरसि तरसे नमः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीगं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अग्ने त्वं पारयानव्यो अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा अस्मान् स्वस्तिभिरति दुर्गानि विश्वा अस्मान् स्वस्तिभिरति दुर्गानि विश्वा अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वा अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वा पूष्य पृथ्वी बहुलां न उर्वी पूश्च पृथ्वी बहुला न उर्वी पूश्च पृथ्वी बहुला न उर्वी भवतोकायतनयाय संयोः भवतो गायतनयाय संयोः भवतो गायतनयाय संयोः पूष्य पृथ्वी बहुलां न उर्वी भवतोकायतनयाय संयोः पूश्च पृथ्वी बहुला न उर्वी भवतो गायतनयाय संयोः पूश्च पृथ्वी बहुला न उर्वी भवतो गायतनयाय संयोः विश्वानिनो दुर्गः विश्वानिनो दुर्गः विश्वानिनो दुर्गः जातवेदः सिन्धुन् जातवेदः सिन्धुन् जातवेदः सिन्धुन् न नावा दुरितातिपर्षि न नावा दुरितातिपर्षि न नावा दुरितातिपर्षि विश्वानिनो दुर्गः जातवेदः सिन्धुन्न नावा दुरितातिपर्षि विश्वानिनो दुर्गः जातवेदः सिन्धुन्न नावा दुरितातिपर्षि विश्वानिनो दुर्गः जातवेदः सिन्धुन्न नावा दुरितातिपर्षि अग्ने अत्रिवन्मनसा अग्ने अत्रिवन्मनसा अग्ने अत्रिवन्मनसा गृह्णानो ओस्माकम् गृह्णानो ओस्माकम् गृह्णानो ओस्माकम् बोध्यविता तनूनाम् बोध्यविता तनूनाम् बोध्यविता तनूनाम् अग्ने
अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविता तनूनाम् अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोढ्यविता तनूनाम् अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोढ्यविता तनूनाम् विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावा दुरितातिपर्षि अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्यविता तनूनाम् विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावदुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोढ्यविता तनूनाम् विश्वानि नो दुर्गः जातवेदः सिन्धुन्न नावदुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोढ्यविता तनूनाम् पृतनाजितागुं सहमानम् पृतनाजितगं सहमानम् पृतनाजितगं सहमानम् उग्रमग्निगुं हुवेम उक्रमग्निगं हुवेम उक्रमग्निगं हुवेम परमार्थतस्थात् परमात्सधस्तात् परमात्सधस्तात् पृतनाजितागुं सहमानमुग्रमग्निगुं हुवेम परमार्थतस्थात् पृतनाजितगं सहमानमुग्रमग्निगं हुवेम परमात्सधस्तात् पृतनाजितगं सहमानमुग्रमग्निगं हुवेम परमात्सधस्तात् स नः पर्षदति स नः पर्षदधि स नः पर्षदधि दुर्गाणि विश्वा क्षामद्देवो दुर्गानि विश्वा क्षामत्तेवो दुर्गानि विश्वा क्षामत्तेवो अतिदुरितात्यग्निः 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 स नः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः स नः पर्षदति दुर्गानि विश्वा क्षामत्तेवो अतिदुरितात्यग्निः स नः पर्षदति दुर्गानि विश्वा क्षामत्तेवो अतिदुरितात्यग्निः पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेम परमार्थतस्थात् स नः पर्षदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः पृतनाजितगं सहमानमुग्रमग्निगं हुवेम परमात्सधस्तात् स नः पर्षदति दुर्गानि विश्वा क्षामत्तेवो अतिदुरितात्यग्निः पृतनाजितगं सहमानमुग्रमग्निगं हुवेम परमात्सधस्तात् स नः पर्षदति दुर्गानि विश्वा क्षामत्तेवो अतिदुरितात्यग्निः प्रत्नोषि कमीत्यो प्रत्नोषि कमीट्यो प्रत्नोषि कमीट्यो अध्वरेषु सनात्यग्निः
च होता अध्वरेषु सनाच्च होता अध्वरेषु सनाच्च होता नव्यश्च सत्सि नव्यश्च सत्सि नव्यश्च सत्सि प्रत्नोषि कामीत्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि प्रत्नोषि कमीट्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि प्रत्नोषि कमीट्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि स्वाञ्चा आग्ने स्वाञ्च आग्ने स्वाञ्च आग्ने तनुवं पिप्रयस्वास्माभ्यम् तनुवं पिप्रयस्वास्मभ्यं तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व च सौभगमायजस्व च सौभगमायजस्व स्वाञ्चा आग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व स्वाञ्च आग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व स्वाञ्च आग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व प्रत्नोषि कामीत्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि स्वाञ्चा आग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व प्रत्नोषि कमीट्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि स्वाञ्च आग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व प्रत्नोषि कमीट्यो अध्वरेषु सनाच्च होता नव्यश्च सत्सि स्वाञ्च आग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजो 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 निषिक्तं तवेन्द्र निषिक्तन्तवे इन्द्र निषिक्तन्तवे इन्द्र विष्णोरनुसञ्चरेम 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 गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्र विष्णोरनुसञ्चरेम गोभिर्जुष्टमयुजो निषिक्तन्तवे इन्द्र विष्णोरनुसञ्चरेम गोभिर्जुष्टमयुजो निषिक्तन्तवे इन्द्र विष्णोरनुसञ्चरेम नाकस्य पृष्ठं नाकस्य पृष्ठं नाकस्य पृष्ठम् अभिसंवसानो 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 वैष्णवीर्लोक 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 इकमादयन्ताम् इहमादयन्ताम् इहमादयन्ताम् नाकस्य पृष्ठमभिसंवस् नाकस्य पृष्ठमभिसंवसानो वैष्णवीर्लोक इकमादयन्ताम् नाकस्य पृष्ठमभिसंवसानो वैष्णवीर्लोक इहमादयन्ताम् नाकस्य पृष्ठमभिसंवसानो वैष्णवीर्लोक इहमादयन्ताम्
गोभिर्जुष्टमयुजो निषिक्तं तवीन्द्रविष्णोरनुसञ्चरेम न कस्य पृष्ठमभि संवसानो वैष्णवीन् लोक इकमादयन्ताम् गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम न कस्य पृष्ठमपि संवसा नो वैष्णवीर्लोक इह मादयन्ताम् गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम न कस्य पृष्ठमभि संवसा नो वैष्णवीर्लोक इह मादयन्ताम् कात्यायनाय विद्महे कात्यायनाय विद्महे कात्यायनाय विद्महे कन्याकुमारि धीमहि कन्याकुमारि धीमहि कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् तन्नो दुर्गिः प्रचोदयात् तन्नो दुर्गिः प्रचोदयात् ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुन्दुरितात्यग्निः ॐ जातवेदसे सुनवामसो ममराति यतो निदहाति वेदः स नः पर्षदति दुर्गाणि विश्वा नावेव सिन्धुन्दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गान् देवीगं शरणमहं प्रपद्ये सुतरसि तरसे नमः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गान् देवीगं शरणमहं प्रपद्ये सुतरसि तरसे नमः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूष्य पृथ्वी बहुलां न उर्वी भवातोकायतनयाय यशयोः अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुला न उर्वी भवतोकायतनया यशयोः विश्वानिनो दुर्गः जातवेदः सिन्धुन्न नावा दुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनाम् विश्वानिनो दुर्गः जातवेदः सिन्धुन्न नावदुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानोऽस्माकं बोध्यविता तनूनाम् वृतनाजितगुं सहमानमुक्रमग्निगुं हुवेम परमात्सधस्थात् स नः पर्षदति दुर्गाणि विश्वा क्षामद्देवो
अतिदुरितात्यग्निः पृतनाजितगं सहमानमुक्रमग्निगं हुवेम परमात् सधस्तात् स नः पर्षदधिदुर्गानि विश्वाक्षामत्देवो अतिदुरितात्यग्निः प्रप्नोषि कमीत्यो अध्वरेषु सनाच्च होतानव्यश्च सत्सि स्वाञ्चाग्नितनुवं पिप्रयस्वास्मभ्यं च सौभगमाय च स्वा प्रत्नोषि कमेट्यो अथ वरेषु सनाच्च होतानो व्यश्च सत्सि स्वाञ्चाग्ने तनुवं पिप्रयस्वास्मभ्यं च सौभगमायजस्वा गोभ्यजुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभि संवसानो वैष्णवीं लोक इकमादयन्ताम् गोभिर्जुष्टमयुजो निषिक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभि संवसा नो वैष्णवीर्लोक इह मादयन्ताम् ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ शान्ति शान्ति शान्तिः